देवी नारायणीयं दशकम् 8। अताघ कृष्ण शृणु चिन्तयालं गृहाश्रमस्ते न च बन्धकृत् स्यात् बन्धस्य मुक्तेश्च मनो हि हेतुः मनोजयार्धं वच विश्वदात्रे यस्या प्रसादे सफलं समस्तं यदप्रसादे विफलं समस्तं माहात्म्यं यस्या विदितं जगत्सु मया कृतं भागवतं शृणुत्वं विष्णुर्जगत्येकसमुद्रलीने बालशयानो वटपत्र एकः स्वबालता हेतुविचारमग्नः शुश्रावकामपि अशरीरिवाचं सनातनं सत्यमहं मदण्यते सत्यं न च स्यादहमेव सर्वं श्रुत्वेदमुर्मीलितदृष्टिरेष स्मिताननां त्वां जननीं ददर्श चतुर्भुजा शङ्खगदारिपद्मधरा कृपाद्यै सह शक्तिजालैः स्थिता जलोपरि अमलाम्बरा त्वं प्रहृष्टचित्तं हरिमेव मात किं विस्मयेनाच्युत विस्मृताहं त्वया पराशक्तिमहाप्रभावात् सा निर्गुणा वाङ्मनसोरगम्य मां सात्विकीं शक्तिमवेहि लक्ष्मीं श्रुतस्त्वया यस्त्वशरीरि शब्दो हिताय ते देवतया स उक्तः अयं हि सर्वश्रुतिशास्त्रसारो मा विस्मरेमं हृदि रक्षणीयं नातः परं ज्ञेयमवेहि किञ्चित् प्रियोऽसि देव्या शृणु मे वचस्त्वं त्वर्णाभिपद्मा द्रुहिणो भवेत् स कर्ता जगत्पालय तत्समस्तम् भ्रूमध्यतः पद्मभवस्य कोपाद् रुद्रो भविष्यन् सकलं हरे च देवीं सदा संस्मरतेस्तु भद्रम् एवं निगद्याशुतिरो ददात हरेरिदं ज्ञानमजस्य लब्धम् अजासुरश्चेश्च ततो ममापि मया त्विदं विस्तरतः सुतोक्तं यत्सूरयो भागवतं वदन्ति देव्या महत्त्वं खलु वर्ण्यतेऽत्र यद्भक्तिमाप्तस्य गृहेण बन्धः यद्भक्तिहीनः स्वगृहेऽपि बद्धो राजापि मुक्तो जनको गृहस्थः विदेहराजं तमवाप्य पृष्ट्वा स्वधर्मशङ्का परिहृत्य धीरः फलेष्वसक्तः कुरु कर्म तेन कर्मक्षयस्य तव भद्रमस्तु श्रुत्वेति सद्य शुक आश्रमात् स प्रस्थाय वैदेहपुरं समेत्य प्रत्युद्गतः सर्वजनैः नृपाय निवेदयत् स्वागमनस्य हेतुं गृहस्थधर्मस्य महत्त्वमस्माद् विज्ञाय धीमान् सशुको विवृत्तः पित्राश्रमं प्राप्य सुतां पितॄणां व्यासेति हृष्टे गृहिणीं चकार उत्पाद्य पुत्रां चतुरः सुतां च गृहस्थधर्मान् विधिनाचरन् सः प्रदाय चैनामुनये अनुहाय बभूव काले कृतसर्वकृत्यः हित्वा आश्रमं तातमपीशशैल शृङ्गे तपस्वी सहसोत्पदन्के बभौ सभास्वानिव तद्वियोग खिन्नं शिवो व्यासमसान्त्वयच्च सर्वत्र शङ्काकुलमेव चित्तं ममेह विक्षिप्तमधीरमार्तं कर्तव्यमूढोऽस्मि सदा शिवे मा धीरं कुरु त्वं वरदे नमस्ते अपारे महादुस्तरे अत्यन्तघोरे विपत्सागरे मज्जतां देहभाजां त्वमेका गतिर्देवि निस्तारहेतुः नमस्ते जगद्धारिणे त्रायि दुर्गे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय।